प्रिय भक्तों नमस्कार। आज से शारदीय नवरात्रि 2025 प्रारंभ हो रहे हैं। शारदीय नवरात्रि की आपको मंगलमय ढेरों शुभकामना। इस बार माँ दुर्गा जी गज में सवार होकर आएंगी। प्रातःकाल जल्दी उठें, स्नान आदि से निवृत्त होकर शुद्ध वस्त्र पहन लें। प्रातः 6 बजे से लेकर 7:30 एवं उसके बाद 9 बजे से लेकर मध्यान्ह 12:30 बजे तक शुभ मुहूर्त में कलश की स्थापना करें। कलश के पास ही देसी घी का दीपक जलाएं। एक चौकी में लाल रंग का शुद्ध वस्त्र बिछाएं। उसके ऊपर माता दुर्गा जी की प्रतिमा अथवा फोटो को स्थापित करें। नवरात्रि के प्रथम दिन में माँ दुर्गा जी शैलपुत्री के रूप में पूजी जाती हैं। आज के दिन आप शैलपुत्री माता के स्तोत्र मंत्र का पाठ करें और यदि आप संपूर्ण दुर्गा सप्तशती का पाठ करते हैं तो पाठ के प्रारंभ में दुर्गा कवच का पाठ, अर्गला स्तोत्र एवं कीलक स्तोत्र का पाठ करने के बाद दुर्गा सप्तशती प्रथम अध्याय से लेकर 13 अध्यायों तक का पाठ करें। यदि समय का अभाव है तो प्रथम अध्याय एवं द्वितीय अध्याय का पाठ करें और पाठ के अंत में शुद्ध कुंजिका स्तोत्र का पाठ करें, क्षमा प्रार्थना करें। इस प्रकार से आप नवरात्रि के दिनों में माँ की आराधना करें। आइए आज के वीडियो में हम माता शैलपुत्री की पूजा प्रारंभ कर। ओम देवी शैलपुत्र्यै नमः। वंदे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु माँ शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वंदे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटानामालङ्कारभूषिता प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखे क्षीणमध्यां नितम्बनीं। प्रथमदुर्गा त्वं हि भवसागरः तारणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोजननी त्वं हि परमानन्दप्रदीयमान सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी। ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी। श्रींकार पातु वदने लावण्या महेश्वरी। हुंकार पातु हृदयं तारिणी शक्ति स्वघृता। फट्कार पातु सर्वांगे सर्वसिद्धिफलप्रदा। हिमालयराजकृता शैलपुत्री स्तुतिः। हिमालय उवाच। मातस्त्वं कृपया गृहे मम सुता जातासि नित्यापि। यद्भाग्यं मे बहुजन्म जन्मजनितं मन्ये महत्पुण्यदं। दृष्टं रूपमिदं परात्परतरां मूर्तिं भवान्या अपि। माहेशीं प्रतिदर्शयासु कृपया विश्वेशि तुभ्यं नमः। श्रीदेव्युवाच। ददामि चक्षुस्ते दिव्यं पश्य मे रूपमैश्वरं। छिन्धि हृत्संशयं विद्धि सर्वदेवमयीं पितः। श्रीमहादेव उवाच। इत्युक्त्वा तं गिरिश्रेष्ठं दत्त्वा विज्ञानमुत्तमं स्वरूपं दर्शयामास दिव्यं माहेश्वरं तदा। शशिकोटिप्रभं चारु चन्द्रार्धकृतशेखरं त्रिशूलवरहस्तं च जटामण्डितमस्तकं भयानकं घोररूपं कालानलसहस्रभं पञ्चवक्त्रं त्रिनेत्रं च नागयज्ञोपवीतिनं द्विपिचर्माम्बरधरं नागेन्द्रकृतभूषणम्। एवं विलोक्य तद्रूपं विस्मितो हिमवान् पुनः प्रोवाच वचनं माता रूपमन्यत् प्रदर्शय। ततः संहृत्य तद्रूपं दर्शयामास तत्क्षणात् रूपमन्यन्मुनिश्रेष्ठ विश्वरूपा सनातनी। शरच्चन्द्रनिभं चारु मुकुटोज्ज्वलमस्तकं शङ्खचक्रगदापद्म हस्तं नेत्रत्रयोज्ज्वलं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं योगीन्द्रवृन्दसंवन्द्यं सुचारुचरणाम्बुजं सर्वतः पाणिपादं च सर्वतोक्षिशिरोमुखं। दृष्ट्वा तदेतत्परमं रूपं सा हिमवान् पुनः प्रणम्य तनयां प्राह विस्मयोत्फुल्ललोचनः। हिमालय उवाच मातस्तवेदं परमं रूपमैश्वरमुत्तमं विस्मितोऽस्मि समालोक्य रूपमन्यत्र दर्शय। त्वं यस्य सोऽह्यशोच्यो हि धन्यश्च परमेश्वरी अनुगृहीष्व मातर्मां कृपया त्वां नमो नमः। श्रीमहादेव उवाच इत्युक्ता सा तदा पित्रा शैलराजेन पार्वती तद्रूपमपि संहृत्य दिव्यं रूपं समादधे। नीलोत्पलदलश्यामं वनमालाविभूषितं शङ्खचक्रगदापद्ममभिव्यक्तं चतुर्भुजम्। एवं विलोक्य तद्रूपं शैलानामधिपस्ततः कृताञ्जलिपुटः स्थित्वा हर्षेण महतायुतः स्तोत्रेणानेन तां देवीं तुष्टाव परमेश्वरीं सर्वदेवमयीमाद्यां ब्रह्मविष्णुशिवात्मिकां। हिमालय उवाच मातः सर्वमयि प्रसीद परमे विश्वेशि विश्वाश्रये त्वं सर्वं न हि किञ्चिदस्ति भुवने तत्त्वं त्वदन्यक्षिवे। त्वं विष्णुर्गिरिशस्त्वमेव नितरां धातासि शक्तिः परा। किं वर्ण्यं चरितं त्वचिन्त्य चरिते ब्रह्माद्यगम्यं मया। त्वं स्वाहाखिलदेवतृप्तिजननी विश्वेशि त्वं वै स्वधा। पितॄणामपि तृप्तिकारणमसि त्वं देवदेवात्मिका। हव्यं कव्यमपि त्वमेव नियमो यज्ञस्तपो दक्षिणा। त्वं स्वर्गादिफलं समस्तफलदे देवेशि तुभ्यं नमः। रूपं सूक्ष्मतमं परात्परतरं यद्योगिनो विद्यया शुद्धं ब्रह्ममयं वदन्ति परमं मातः सुदृप्तं तव। वाचा दुर्विषयं मनोतिगमपि त्रैलोक्यबीजं शिवे भक्त्याहं प्रणमामि देवि वरदे विश्वेश्वरी त्राहि माम्। उद्यत्सूर्यसहस्रभां मम गृहे जातां स्वयं लीलया देवीमष्टभुजां विशालनयनां बालेन्दुमौलिं शिवाम्। उद्यत्कोटिशशाङ्ककान्तिनयनां बालां त्रिनेत्रां परां भक्त्या त्वां प्रणमामि विश्वजननी देवी प्रसीदाम्बिके। रूपं ते रजताद्रिकान्तिविमलं नागेन्द्रभूषोज्ज्वलं घोरं पञ्चमुखाम्बुजत्रिनयनैः इमैः समुद्भासितं। चन्द्रार्धाङ्कितमस्तकं धृतजटाजूटं शरण्ये शिवे। भक्त्याहं प्रणमामि विश्वजननी त्वां त्वं प्रसीदाम्बिके। रूपं ते शारदचन्द्रकोटिसदृशं दिव्याम्बरं शोभनं दिव्यैराभरणैर्विराजितमलं कान्त्या जगन्मोहनं। दिव्यैर्बाहुचतुष्टयैर्युतमहं वन्दे शिवे भक्तितः। पादाब्जं जननि प्रसीद निखिल ब्रह्मादिदेवस्तुते। रूपं ते नवनीरदद्युतिरुचि फुल्लाब्जनेत्रोज्ज्वलं कान्त्या विश्वविमोहनं स्मितमुखं रत्नाङ्गदैर्भूषितं। बिभ्राजद्वनमालया विलसितो रस्कं जगत्तारिणी भक्त्याहं प्रणतोऽस्मि देवि कृपया दुर्गे प्रसीदाम्बिके। मातः कः परिवर्णितुं तव गुणं रूपं च विश्वात्मकं शक्तो देवि जगत्त्रये बहुगुणैर्देवोऽथवा मानुषः। तत्किं स्वल्पमतिब्रवीमि करुणां कृत्वा सुकीयैर्गुणैर्नो मां मोहय मायया परमया विश्वेशि तुभ्यं नमः। अद्य मे सफलं जन्म तपश्च सफलं मम यत्त्वं त्रिजगतां माता मत्पुत्री त्वमुपागता। धन्योऽहं कृतकृत्योऽहं मातस्त्वनिजलीलया नित्यापि मद्गृहे जाता पुत्री भावेन वै यतः। ॐ देवी शैलपुत्र्यै नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटानामालङ्कारभूषिता प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखे क्षीणमध्यां नितम्बनीं। प्रथमदुर्गा त्वं हि भवसागरः तारणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोजननी त्वं हि परमानन्दप्रदीयमान सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी। ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी। श्रींकार पातु वदने लावण्या महेश्वरी। हुंकार पातु हृदयं तारिणी शक्ति स्वघृता। फट्कार पातु सर्वांगे सर्वसिद्धिफलप्रदा। हिमालयराजकृत शैलपुत्री स्तुतिः। हिमालय उवाच। मातस्त्वं कृपया गृहे मम सुता जातासि नित्यापि। यद्भाग्यं मे बहुजन्म जन्मजनितं मन्ये महत्पुण्यदम्। दृष्टं रूपमिदं परात्परतरां मूर्तिं भवान्या अपि माहेशीं प्रतिदर्शयासु कृपया विश्वेशि तुभ्यं नमः। श्रीदेव्युवाच। ददामि चक्षुस्ते दिव्यं पश्य मे रूपमैश्वरं छिन्धि हृत्संशयं विद्धि सर्वदेवमयीं पितः। श्रीमहादेव उवाच। इत्युक्त्वा तं गिरिश्रेष्ठं दत्त्वा विज्ञानमुत्तमं स्वरूपं दर्शयामास दिव्यं माहेश्वरं तदा। शशिकोटिप्रभं चारु चन्द्रार्धकृतशेखरं त्रिशूलवरहस्तं च जटामण्डितमस्तकं भयानकं घोररूपं कालानलसहस्रभं पञ्चवक्त्रं त्रिनेत्रं च नागयज्ञोपवीतिनं द्विपिचर्माम्बरधरं नागेन्द्रकृतभूषणम्। एवं विलोक्य तद्रूपं विस्मितो हिमवान् पुनः प्रोवाच वचनं माता रूपमन्यत् प्रदर्शय। ततः संहृत्य तद्रूपं दर्शयामास तत्क्षणात् रूपमन्यन्मुनिश्रेष्ठ विश्वरूपा सनातनी। शरच्चन्द्रनिभं चारु मुकुटोज्ज्वलमस्तकं शङ्खचक्रगदा पद्म हस्तं नेत्रत्रयोज्ज्वलं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं योगीन्द्रवृन्दसंवन्द्यं सुचारुचरणाम्बुजं सर्वतः पाणिपादं च सर्वतोक्षिशिरोमुखं दृष्ट्वा तदेतत्परमं रूपं सा हिमवान् पुनः प्रणम्य तनयां प्राह विस्मयोत्फुल्ललोचनः। हिमालय उवाच। मातस्तवेदं परमं रूपमैश्वरमुत्तमं विस्मितोऽस्मि समालोक्य रूपमन्यत्र दर्शय। त्वं यस्य सोऽह्यशोच्यो हि धन्यश्च परमेश्वरी। अनुगृहीष्व मातर्मां कृपया त्वां नमो नमः। श्रीमहादेव उवाच। इत्युक्ता सा तदा पित्रा शैलराजेन पार्वती तद्रूपमपि संहृत्य दिव्यं रूपं समादधे। नीलोत्पलदलश्यामं वनमालाविभूषितं शङ्खचक्रगदा पद्ममभिव्यक्तं चतुर्भुजम्। एवं विलोक्य तद्रूपं शैलानामधिपस्ततः कृताञ्जलिपुटः स्थित्वा हर्षेण महतायुतः स्तोत्रेणानेन तां देवीं तुष्टाव परमेश्वरीं सर्वदेवमयीमाद्यां ब्रह्मविष्णुशिवात्मिकां। हिमालय उवाच। मातः सर्वमयी प्रसीद परमे विश्वेशि विश्वाश्रये त्वं सर्वं न हि किञ्चिदस्ति भुवने तत्त्वं त्वदन्यक्षिवे। त्वं विष्णुर्गिरिशस्त्वमेव नितरां धातासि शक्तिः परा। किं वर्ण्यं चरितं त्वचिन्त्य चरिते ब्रह्माद्यगम्यं मया। त्वं स्वाहाखिलदेवतृप्तिजननी विश्वेशि त्वं वै स्वधा। पितॄणामपि तृप्तिकारणमसि त्वं देवदेवात्मिका। हव्यं कव्यमपि त्वमेव नियमो यज्ञस्तपो दक्षिणा। त्वं स्वर्गादिफलं समस्तफलदे देवेशि तुभ्यं नमः। रूपं सूक्ष्मतमं परात्परतरं यद्योगिनो विद्यया शुद्धं ब्रह्ममयं वदन्ति परमं मातः सुदृप्तं तव। वाचा दुर्विषयं मनोतिगमपि त्रैलोक्यबीजं शिवे भक्त्याहं प्रणमामि देवि वरदे विश्वेश्वरी त्राहि माम्। उद्यत्सूर्यसहस्रभां मम गृहे जातां स्वयं लीलया देवीमष्टभुजां विशालनयनां बालेन्दुमौलिं शिवाम्। उद्यत्कोटिशशाङ्ककान्तिनयनां बालां त्रिनेत्रां परां भक्त्या त्वां प्रणमामि विश्वजननी देवी प्रसीदाम्बिके। रूपं ते रजताद्रिकान्तिविमलं नागेन्द्रभूषोज्ज्वलं घोरं पञ्चमुखाम्बुजत्रिनयनै इमैः समुद्भासितं। चन्द्रार्धाङ्कितमस्तकं धृतजटाजूटं शरण्ये शिवे भक्त्याहं प्रणमामि विश्वजननी त्वां त्वं प्रसीदाम्बिके। रूपं ते शारदचन्द्रकोटिसदृशं दिव्याम्बरं शोभनं दिव्यैराभरणैर्विराजितमलं कान्त्या जगन्मोहनं। दिव्यैर्बाहुचतुष्टयैर्युतमहं वन्दे शिवे भक्तितः पादाब्जं जननि प्रसीद निखिल ब्रह्मादिदेवस्तुते। रूपं ते नवनीरदद्युतिरुचि फुल्लाब्जनेत्रोज्ज्वलं कान्त्या विश्वविमोहनं स्मितमुखं रत्नाङ्गदैर्भूषितं। बिभ्राजद्वनमालया विलसितो रस्कं जगत्तारिणी भक्त्याहं प्रणतोऽस्मि देवि कृपया दुर्गे प्रसीदाम्बिके। मातः कः परिवर्णितुं तव गुणं रूपं च विश्वात्मकं शक्तो देवि जगत्त्रये बहुगुणैर्देवोऽथवा मानुषः। तत्किं स्वल्पमतिब्रवीमि करुणां कृत्वा सुकीयैर्गुणैर्नो मां मोहय मायया परमया विश्वेशि तुभ्यं नमः। अद्य मे सफलं जन्म तपश्च सफलं मम यत्त्वं त्रिजगतां माता मत्पुत्री त्वमुपागता। धन्योऽहं कृतकृत्योऽहं मातस्त्वनिजलीलया नित्यापि मद्गृहे जाता पुत्री भावेन वै यतः। ॐ देवी शैलपुत्र्यै नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटानामालङ्कारभूषिता प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखे क्षीणमध्यां नितम्बनीं। प्रथमदुर्गा त्वं हि भवसागरः तारणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोजननी त्वं हि परमानन्दप्रदीयमान सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी। ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी। श्रींकार पातु वदने लावण्या महेश्वरी। हुंकार पातु हृदयं तारिणी शक्तिस्वघृता। फट्कार पातु सर्वांगे सर्वसिद्धिफलप्रदा। हिमालयराजकृता शैलपुत्री स्तुतिः। हिमालय उवाच। मातस्त्वं कृपया गृहे मम सुता जातासि नित्यापि। यद्भाग्यं मे बहुजन्म जन्मजनितं मन्ये महत्पुण्यदं। दृष्टं रूपमिदं परात्परतरां मूर्तिं भवान्या अपि। माहेशीं प्रतिदर्शयासु कृपया विश्वेशि तुभ्यं नमः। श्रीदेव्युवाच। ददामि चक्षुस्ते दिव्यं पश्य मे रूपमैश्वरं। छिन्धि हृत्संशयं विद्धि सर्वदेवमयीं पितः। श्रीमहादेव उवाच। इत्युक्त्वा तं गिरिश्रेष्ठं दत्त्वा विज्ञानमुत्तमं। स्वरूपं दर्शयामास दिव्यं माहेश्वरं तदा। शशिकोटिप्रभं चारु चन्द्रार्धकृतशेखरं। त्रिशूलवरहस्तं च जटामण्डितमस्तकं। भयानकं घोररूपं कालानलसहस्रभं। पञ्चवक्त्रं त्रिनेत्रं च नागयज्ञोपवीतिनं। द्विपिचर्माम्बरधरं नागेन्द्रकृतभूषणम्। एवं विलोक्य तद्रूपं विस्मितो हिमवान् पुनः। प्रोवाच वचनं माता रूपमन्यत् प्रदर्शय। ततः संहृत्य तद्रूपं दर्शयामास तत्क्षणात्। रूपमन्यन्मुनिश्रेष्ठ विश्वरूपा सनातनी। शरच्चन्द्रनिभं चारु मुकुटोज्ज्वलमस्तकं। शङ्खचक्रगदा पद्म हस्तं नेत्रत्रयोज्ज्वलं। दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं। योगीन्द्रवृन्दसंवन्द्यं सुचारुचरणाम्बुजं। सर्वतः पाणिपादं च सर्वतोक्षिशिरोमुखं। दृष्ट्वा तदेतत्परमं रूपं सा हिमवान् पुनः। प्रणम्य तनयां प्राह विस्मयोत्फुल्ललोचनः। हिमालय उवाच। मातस्तवेदं परमं रूपमैश्वरमुत्तमं। विस्मितोऽस्मि समालोक्य रूपमन्यत्र दर्शय। त्वं यस्य सोऽह्यसोच्यो हि धन्यश्च परमेश्वरी। अनुगृहीष्व मातर्मां कृपया त्वां नमो नमः। श्रीमहादेव उवाच। इत्युक्ता सा तदा पित्रा शैलराजेन पार्वती। तद्रूपमपि संहृत्य दिव्यं रूपं समादधे। नीलोत्पलदलश्यामं वनमालाविभूषितं। शङ्खचक्रगदा पद्ममभिव्यक्तं चतुर्भुजम्। एवं विलोक्य तद्रूपं शैलानामधिपस्ततः। कृताञ्जलिपुटः स्थित्वा हर्षेण महतायुतः। स्तोत्रेणानेन तां देवीं तुष्टाव परमेश्वरीं। सर्वदेवमयीमाद्यां ब्रह्मविष्णुशिवात्मिकां। हिमालय उवाच। मातः सर्वमयी प्रसीद परमे विश्वेशि विश्वाश्रये। त्वं सर्वं न हि किञ्चिदस्ति भुवने तत्त्वं त्वदन्यक्षिवे। त्वं विष्णुर्गिरिशस्त्वमेव नितरां धातासि शक्तिः परा। किं वर्ण्यं चरितं त्वचिन्त्य चरिते ब्रह्माद्यगम्यं मया। त्वं स्वाहाखिलदेवतृप्तिजननी विश्वेशि त्वं वै स्वधा। पितॄणामपि तृप्तिकारणमसि त्वं देवदेवात्मिका। हव्यं कव्यमपि त्वमेव नियमो यज्ञस्तपो दक्षिणा। त्वं स्वर्गादिफलं समस्तफलदे देवेशि तुभ्यं नमः। रूपं सूक्ष्मतमं परात्परतरं यद्योगिनो विद्यया। शुद्धं ब्रह्ममयं वदन्ति परमं मातः सुदृप्तं तव। वाचा दुर्विषयं मनोतिगमपि त्रैलोक्यबीजं शिवे भक्त्याहं प्रणमामि देवि वरदे विश्वेश्वरी त्राहि माम्। उद्यत्सूर्यसहस्रभां मम गृहे जातां स्वयं लीलया देवीमष्टभुजां विशालनयनां बालेन्दुमौलिं शिवाम्। उद्यत्कोटिशशाङ्ककान्तिनयनां बालां त्रिनेत्रां परां भक्त्या त्वां प्रणमामि विश्वजननी देवी प्रसीदाम्बिके। रूपं ते रजताद्रिकान्तिविमलं नागेन्द्रभूषोज्ज्वलं घोरं पञ्चमुखाम्बुजत्रिनयनै इमैः समुद्भासितं। चन्द्रार्धाङ्कितमस्तकं धृतजटाजूटं शरण्ये शिवे भक्त्याहं प्रणमामि विश्वजननी त्वां त्वं प्रसीदाम्बिके। रूपं ते शारदचन्द्रकोटिसदृशं दिव्याम्बरं शोभनं दिव्यैराभरणैर्विराजितमलं कान्त्या जगन्मोहनं। दिव्यैर्बाहुचतुष्टयैर्युतमहं वन्दे शिवे भक्तितः पादाब्जं जननि प्रसीद निखिल ब्रह्मादिदेवस्तु ते। रूपं ते नवनीरदद्युतिरुचि फुल्लाब्जनेत्रोज्ज्वलं कान्त्या विश्वविमोहनं स्मितमुखं रत्नाङ्गदैर्भूषितं। बिभ्राजद्वनमालया विलसितो रस्कं जगत्तारिणी भक्त्याहं प्रणतोऽस्मि देवि कृपया दुर्गे प्रसीदाम्बिके। मातः कः परिवर्णितुं तव गुणं रूपं च विश्वात्मकं शक्तो देवि जगत्त्रये बहुगुणैर्देवोऽथवा मानुषः। तत्किं स्वल्पमतिब्रवीमि करुणां कृत्वा सुकीयैर्गुणैर्नो मां मोहय मायया परमया विश्वेशि तुभ्यं नमः। अद्य मे सफलं जन्म तपश्च सफलं मम यत्त्वं त्रिजगतां माता मत्पुत्री त्वमुपागता। धन्योऽहं कृतकृत्योऽहं मातस्त्वनिजलीलया नित्यापि मद्गृहे जाता पुत्री भावेन वै यतः। ॐ देवी शैलपुत्र्यै नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटानामालङ्कारभूषिता प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखे क्षीणमध्यां नितम्बनीं। प्रथमदुर्गा त्वं हि भवसागरः तारणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोजननी त्वं हि परमानन्दप्रदीयमान सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी। ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी। श्रींकार पातु वदने लावण्या महेश्वरी। हुंकार पातु हृदयं तारिणी शक्ति स्वघृता। फट्कार पातु सर्वांगे सर्वसिद्धि फलप्रदा। हिमालयराजकृत शैलपुत्री स्तुतिः। हिमालय उवाच। मातस्त्वं कृपया गृहे मम सुता जातासि नित्यापि। यद्भाग्यं मे बहुजन्म जन्मजनितं मन्ये महत्पुण्यदं। दृष्टं रूपमिदं परात्परतरां मूर्तिं भवान्या अपि। माहेशीं प्रतिदर्शयासु कृपया विश्वेशि तुभ्यं नमः। श्रीदेव्युवाच। ददामि चक्षुस्ते दिव्यं पश्य मे रूपमैश्वरं। छिन्धि हृत्संशयं विद्धि सर्वदेवमयीं पितः। श्रीमहादेव उवाच। इत्युक्त्वा तं गिरिश्रेष्ठं दत्त्वा विज्ञानमुत्तमं। स्वरूपं दर्शयामास दिव्यं माहेश्वरं तदा। शशिकोटिप्रभं चारु चन्द्रार्धकृतशेखरं। त्रिशूलवरहस्तं च जटामण्डितमस्तकं। भयानकं घोररूपं कालानलसहस्रभं। पञ्चवक्त्रं त्रिनेत्रं च नागयज्ञोपवीतिनं। द्विपिचर्माम्बरधरं नागेन्द्रकृतभूषणम्। एवं विलोक्य तद्रूपं विस्मितो हिमवान् पुनः। प्रोवाच वचनं माता रूपमन्यत् प्रदर्शय। ततः संहृत्य तद्रूपं दर्शयामास तत्क्षणात्। रूपमन्यन्मुनिश्रेष्ठ विश्वरूपा सनातनी। शरच्चन्द्रनिभं चारु मुकुटोज्ज्वलमस्तकं। शङ्खचक्रगदा पद्म हस्तं नेत्रत्रयोज्ज्वलं। दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं। योगीन्द्रवृन्दसंवन्द्यं सुचारुचरणाम्बुजं। सर्वतः पाणिपादं च सर्वतोक्षिशिरोमुखं। दृष्ट्वा तदेतत्परमं रूपं सा हिमवान् पुनः। प्रणम्य तनयां प्राह विस्मयोत्फुल्ललोचनः। हिमालय उवाच। मातस्तवेदं परमं रूपमैश्वरमुत्तमं। विस्मितोऽस्मि समालोक्य रूपमन्यत्र दर्शय। त्वं यस्य सोऽह्यशोच्यो हि धन्यश्च परमेश्वरी। अनुगृहीष्व मातर्मां कृपया त्वां नमो नमः। श्रीमहादेव उवाच। इत्युक्ता सा तदा पित्रा शैलराजेन पार्वती। तद्रूपमपि संहृत्य दिव्यं रूपं समादधे। नीलोत्पलदलश्यामं वनमालाविभूषितं। शङ्खचक्रगदा पद्ममभिव्यक्तं चतुर्भुजम्। एवं विलोक्य तद्रूपं शैलानामधिपस्ततः। कृताञ्जलिपुटः स्थित्वा हर्षेण महतायुतः। स्तोत्रेणानेन तां देवीं तुष्टाव परमेश्वरीं। सर्वदेवमयीमाद्यां ब्रह्मविष्णुशिवात्मिकां। हिमालय उवाच। मातः सर्वमयि प्रसीद परमे विश्वेशि विश्वाश्रये। त्वं सर्वं न हि किञ्चिदस्ति भुवने तत्त्वं त्वदन्यक्षिवे। त्वं विष्णुर्गिरिशस्त्वमेव नितरां धातासि शक्तिः परा। किं वर्ण्यं चरितं त्वचिन्त्य चरिते ब्रह्माद्यगम्यं मया। त्वं स्वाहाखिलदेवतृप्तिजननी विश्वेशि त्वं वै स्वधा। पितॄणामपि तृप्तिकारणमसि त्वं देवदेवात्मिका। हव्यं कव्यमपि त्वमेव नियमो यज्ञस्तपो दक्षिणा त्वं स्वर्गादिफलं समस्तफलदे देवेशि तुभ्यं नमः। रूपं सूक्ष्मतमं परात्परतरं यद्योगिनो विद्यया शुद्धं ब्रह्ममयं वदन्ति परमं मातः सुदृप्तं तव। वाचा दुर्विषयं मनोतिगमपि त्रैलोक्यबीजं शिवे भक्त्याहं प्रणमामि देवि वरदे विश्वेश्वरी त्राहि माम्। उद्यत्सूर्यसहस्रभां मम गृहे जातां स्वयं लीलया देवीमष्टभुजां विशालनयनां बालेन्दुमौलिं शिवाम्। उद्यत्कोटिशशाङ्ककान्तिनयनां बालां त्रिनेत्रां परां भक्त्या त्वां प्रणमामि विश्वजननी देवी प्रसीदाम्बिके। रूपं ते रजताद्रिकान्तिविमलं नागेन्द्रभूषोज्ज्वलं घोरं पञ्चमुखाम्बुजत्रिनयनै इमैः समुद्भासितं। चन्द्रार्धाङ्कितमस्तकं धृतजटाजूटं शरण्ये शिवे भक्त्याहं प्रणमामि विश्वजननी त्वां त्वं प्रसीदाम्बिके। रूपं ते शारदचन्द्रकोटिसदृशं दिव्याम्बरं शोभनं दिव्यैराभरणैर्विराजितमलं कान्त्या जगन्मोहनं। दिव्यैर्बाहुचतुष्टयैर्युतमहं वन्दे शिवे भक्तितः पादाब्जं जननि प्रसीद निखिल ब्रह्मादिदेवस्तु ते। रूपं ते नवनीरदद्युतिरुचि फुल्लाब्जनेत्रोज्ज्वलं कान्त्या विश्वविमोहनं स्मितमुखं रत्नाङ्गदैर्भूषितं। बिभ्राजद्वनमालया विलसितो रस्कं जगत्तारिणी भक्त्याहं प्रणतोऽस्मि देवि कृपया दुर्गे प्रसीदाम्बिके। मातः कः परिवर्णितुं तव गुणं रूपं च विश्वात्मकं शक्तो देवि जगत्त्रये बहुगुणैर्देवोऽथवा मानुषः। तत्किं स्वल्पमतिब्रवीमि करुणां कृत्वा सुकीयैर्गुणैर्नो मां मोहय मायया परमया विश्वेशि तुभ्यं नमः। अद्य मे सफलं जन्म तपश्च सफलं मम यत्त्वं त्रिजगतां माता मत्पुत्री त्वमुपागता। धन्योऽहं कृतकृत्योऽहं मातस्त्वनिजलीलया नित्यापि मद्गृहे जाता पुत्री भावेन वै यतः। ॐ देवी शैलपुत्र्यै नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटानामालङ्कारभूषिता प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखे क्षीणमध्यां नितम्बनीं। प्रथमदुर्गा त्वं हि भवसागरः तारणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रींकार पातु वदने लावण्या महेश्वरी हुंकार पातु हृदयं तारिणी शक्तिस्वघृता फट्कार पातु सर्वांगे सर्वसिद्धिफलप्रदा। हिमालयराजकृता शैलपुत्री स्तुतिः। हिमालय उवाच। मातस्त्वं कृपया गृहे मम सुता जातासि नित्यापि यद्भाग्यं मे बहुजन्म जन्मजनितं मन्ये महत्पुण्यदं दृष्टं रूपमिदं परात्परतरां मूर्तिं भवान्या अपि माहेशीं प्रतिदर्शयासु कृपया विश्वेशि तुभ्यं नमः। श्रीदेव्युवाच। ददामि चक्षुस्ते दिव्यं पश्य मे रूपमैश्वरं छिन्धि हृत्संशयं विद्धि सर्वदेवमयीं पितः। श्रीमहादेव उवाच। इत्युक्त्वा तं गिरिश्रेष्ठं दत्त्वा विज्ञानमुत्तमं स्वरूपं दर्शयामास दिव्यं माहेश्वरं तदा। शशिकोटिप्रभं चारु चन्द्रार्धकृतशेखरं त्रिशूलवरहस्तं च जटामण्डितमस्तकं भयानकं घोररूपं कालानलसहस्रभं पञ्चवक्त्रं त्रिनेत्रं च नागयज्ञोपवीतिनं द्वीपिचर्माम्बरधरं नागेन्द्रकृतभूषणम्। एवं विलोक्य तद्रूपं विस्मितो हिमवान् पुनः प्रोवाच वचनं माता रूपमन्यत् प्रदर्शय। ततः संहृत्य तद्रूपं दर्शयामास तत्क्षणात् रूपमन्यन्मुनिश्रेष्ठ विश्वरूपा सनातनी शरच्चन्द्रनिभं चारु मुकुटोज्ज्वलमस्तकं शङ्खचक्रगदापद्म हस्तं नेत्रत्रयोज्ज्वलं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं योगीन्द्रवृन्दसंवन्द्यं सुचारुचरणाम्बुजं सर्वतः पाणिपादं च सर्वतोक्षिशिरोमुखं दृष्ट्वा तदेतत्परमं रूपं सा हिमवान् पुनः प्रणम्य तनयां प्राह विस्मयोत्फुल्ललोचनः। हिमालय उवाच। मातस्तवेदं परमं रूपमैश्वरमुत्तमं विस्मितोऽस्मि समालोक्य रूपमन्यत्र दर्शय। त्वं यस्य सोऽह्यशोच्यो हि धन्यश्च परमेश्वरी अनुगृहीष्व मातर्मां कृपया त्वां नमो नमः। श्रीमहादेव उवाच। इत्युक्ता सा तदा पित्रा शैलराजेन पार्वती तद्रूपमपि संहृत्य दिव्यं रूपं समादधे। नीलोत्पलदलश्यामं वनमालाविभूषितं शङ्खचक्रगदापद्ममभिव्यक्तं चतुर्भुजम्। एवं विलोक्य तद्रूपं शैलानामधिपस्ततः कृताञ्जलिपुटः स्थित्वा हर्षेण महतायुतः स्तोत्रेणानेन तां देवीं तुष्टाव परमेश्वरीं सर्वदेवमयीमाद्यां ब्रह्मविष्णुशिवात्मिकां। हिमालय उवाच। मातः सर्वमयि प्रसीद परमे विश्वेशि विश्वाश्रये त्वं सर्वं न हि किञ्चिदस्ति भुवने तत्त्वं त्वदन्यक्षिवे। त्वं विष्णुर्गिरिशस्त्वमेव नितरां धातासि शक्तिः परा। किं वर्ण्यं चरितं त्वचिन्त्य चरिते ब्रह्माद्यगम्यं मया। त्वं स्वाहाखिलदेवतृप्तिजननी विश्वेशि त्वं वै स्वधा। पितॄणामपि तृप्तिकारणमसि त्वं देवदेवात्मिका। हव्यं कव्यमपि त्वमेव नियमो यज्ञस्तपो दक्षिणा। त्वं स्वर्गादिफलं समस्तफलदे देवेशि तुभ्यं नमः। रूपं सूक्ष्मतमं परात्परतरं यद्योगिनो विद्यया। शुद्धं ब्रह्ममयं वदन्ति परमं मातः सुदृप्तं तव। वाचा दुर्विषयं मनोतिगमपि त्रैलोक्यबीजं शिवे। भक्त्याहं प्रणमामि देवि वरदे विश्वेश्वरी त्राहि माम्। उद्यत्सूर्यसहस्रभां मम गृहे जातां स्वयं लीलया। देवीमष्टभुजां विशालनयनां बालेन्दुमौलिं शिवाम्। उद्यत्कोटिशशाङ्ककान्तिनयनां बालां त्रिनेत्रां परां। भक्त्या त्वां प्रणमामि विश्वजननी देवी प्रसीदाम्बिके। रूपं ते रजताद्रिकान्तिविमलं नागेन्द्रभूषोज्ज्वलं। घोरं पञ्चमुखाम्बुजत्रिनयनै इमैः समुद्भासितं। चन्द्रार्धाङ्कितमस्तकं धृतजटाजूटं शरण्ये शिवे। भक्त्याहं प्रणमामि विश्वजननी त्वां त्वं प्रसीदाम्बिके। रूपं ते शारदचन्द्रकोटिसदृशं दिव्याम्बरं शोभनं। दिव्यैराभरणैर्विराजितमलं कान्त्या जगन्मोहनं। दिव्यैर्बाहुचतुष्टयैर्युतमहं वन्दे शिवे भक्तितः। पादाब्जं जननि प्रसीद निखिल ब्रह्मादिदेवस्तुते। रूपं ते नवनीरदद्युतिरुचि फुल्लाब्जनेत्रोज्ज्वलं। कान्त्या विश्वविमोहनं स्मितमुखं रत्नाङ्गदैर्भूषितं। बिभ्राजद्वनमालया विलसितो रस्कं जगत्तारिणी। भक्त्याहं प्रणतोऽस्मि देवि कृपया दुर्गे प्रसीदाम्बिके। मातः कः परिवर्णितुं तव गुणं रूपं च विश्वात्मकं। शक्तो देवि जगत्त्रये बहुगुणैर्देवोऽथवा मानुषः। तत्किं स्वल्पमतिब्रवीमि करुणां कृत्वा सुकीयैर्गुणैर्नो। मां मोहय मायया परमया विश्वेशि तुभ्यं नमः। अद्य मे सफलं जन्म तपश्च सफलं मम। यत्त्वं त्रिजगतां माता मत्पुत्री त्वमुपागता। धन्योऽहं कृतकृत्योऽहं मातस्त्वनिजलीलया। नित्यापि मद्गृहे जाता पुत्री भावेन वै यतः। ॐ देवी शैलपुत्र्यै नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटानामालङ्कारभूषिता। प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखे क्षीणमध्यां नितम्बनीं। प्रथमदुर्गा त्वं हि भवसागरः तारणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोचननी त्वं हि परमानन्दप्रदीयमान सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रींकार पातु वदने लावण्या महेश्वरी हुंकार पातु हृदयं तारिणी शक्तिस्वघृता फट्कार पातु सर्वांगे सर्वसिद्धिफलप्रदा। हिमालयराजकृत शैलपुत्री स्तुतिः। हिमालय उवाच। मातस्त्वं कृपया गृहे मम सुता जातासि नित्यापि यद्भाग्यं मे बहुजन्म जन्मजनितं मन्ये महत्पुण्यदं दृष्टं रूपमिदं परात्परतरां मूर्तिं भवान्या अपि माहेशीं प्रतिदर्शयासु कृपया विश्वेशि तुभ्यं नमः। श्रीदेव्युवाच। ददामि चक्षुस्ते दिव्यं पश्य मे रूपमैश्वरं छिन्धि हृत्संशयं विद्धि सर्वदेवमयीं पितः। श्रीमहादेव उवाच। इत्युक्त्वा तं गिरिश्रेष्ठं दत्त्वा विज्ञानमुत्तमं स्वरूपं दर्शयामास दिव्यं माहेश्वरं तदा। शशिकोटिप्रभं चारु चन्द्रार्धकृतशेखरं त्रिशूलवरहस्तं च जटामण्डितमस्तकं भयानकं घोररूपं कालानलसहस्रभं पञ्चवक्त्रं त्रिनेत्रं च नागयज्ञोपवीतिनं द्विपिचर्माम्बरधरं नागेन्द्रकृतभूषणम्। एवं विलोक्य तद्रूपं विस्मितो हिमवान् पुनः प्रोवाच वचनं माता रूपमन्यत् प्रदर्शय। ततः संहृत्य तद्रूपं दर्शयामास तत्क्षणात् रूपमन्यन्मुनिश्रेष्ठ विश्वरूपा सनातनी शरच्चन्द्रनिभं चारु मुकुटोज्ज्वलमस्तकं शङ्खचक्रगदापद्म हस्तं नेत्रत्रयोज्ज्वलं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं योगीन्द्रवृन्दसंवन्द्यं सुचारुचरणाम्बुजं सर्वतः पाणिपादं च सर्वतोक्षिशिरोमुखं दृष्ट्वा तदेतत्परमं रूपं सा हिमवान् पुनः प्रणम्य तनयां प्राह विस्मयोत्फुल्ललोचनः। हिमालय उवाच। मातस्तवेदं परमं रूपमैश्वरमुत्तमं विस्मितोऽस्मि समालोक्य रूपमन्यत्र दर्शय। त्वं यस्य सोऽह्यसोच्यो हि धन्यश्च परमेश्वरी अनुगृहीष्व मातर्मां कृपया त्वां नमो नमः। श्रीमहादेव उवाच। इत्युक्ता सा तदा पित्रा शैलराजेन पार्वती तद्रूपमपि संहृत्य दिव्यं रूपं समादधे। नीलोत्पलदलश्यामं वनमालाविभूषितं शङ्खचक्रगदापद्ममभिव्यक्तं चतुर्भुजम्। एवं विलोक्य तद्रूपं शैलानामधिपस्ततः कृताञ्जलिपुटः स्थित्वा हर्षेण महतायुतः। स्तोत्रेणानेन तां देवीं तुष्टाव परमेश्वरीं सर्वदेवमयीमाद्यां ब्रह्मविष्णुशिवात्मिकाम्। हिमालय उवाच। मातः सर्वमयि प्रसीद परमे विश्वेशि विश्वाश्रये त्वं सर्वं न हि किञ्चिदस्ति भुवने तत्त्वं त्वदन्यक्षिवे। त्वं विष्णुर्गिरिशस्त्वमेव नितरां धातासि शक्तिः परा किं वर्ण्यं चरितं त्वचिन्त्य चरिते ब्रह्माद्यगम्यं मया। त्वं स्वाहाखिलदेवतृप्तिजननी विश्वेशि त्वं वै स्वधा पितॄणामपि तृप्तिकारणमसि त्वं देवदेवात्मिका। हव्यं कव्यमपि त्वमेव नियमो यज्ञस्तपो दक्षिणा त्वं स्वर्गादिफलं समस्तफलदे देवेशि तुभ्यं नमः। रूपं सूक्ष्मतमं परात्परतरं यद्योगिनो विद्यया शुद्धं ब्रह्ममयं वदन्ति परमं मातः सुदृप्तं तव। वाचा दुर्विषयं मनोतिगमपि त्रैलोक्यबीजं शिवे भक्त्याहं प्रणमामि देवि वरदे विश्वेश्वरी त्राहि माम्। उद्यत्सूर्यसहस्रभां मम गृहे जातां स्वयं लीलया देवीमष्टभुजां विशालनयनां बालेन्दुमौलिं शिवाम्। उद्यत्कोटिशशाङ्ककान्तिनयनां बालां त्रिनेत्रां परां भक्त्या त्वां प्रणमामि विश्वजननी देवी प्रसीदाम्बिके। रूपं ते रजताद्रिकान्तिविमलं नागेन्द्रभूषोज्ज्वलं घोरं पञ्चमुखाम्बुजत्रिनयनै इमैः समुद्भासितं। चन्द्रार्धाङ्कितमस्तकं धृतजटाजूटं शरण्ये शिवे भक्त्याहं प्रणमामि विश्वजननी त्वां त्वं प्रसीदाम्बिके। रूपं ते शारदचन्द्रकोटिसदृशं दिव्याम्बरं शोभनं दिव्यैराभरणैर्विराजितमलं कान्त्या जगन्मोहनं दिव्यैर्बाहुचतुष्टयैर्युतमहं वन्दे शिवे भक्तितः पादाब्जं जननि प्रसीद निखिल ब्रह्मादिदेवस्तु ते। रूपं ते नवनीरदद्युतिरुचि फुल्लाब्जनेत्रोज्ज्वलं कान्त्या विश्वविमोहनं स्मितमुखं रत्नाङ्गदैर्भूषितं। बिभ्राजद्वनमालया विलसितो रस्कं जगत्तारिणी भक्त्याहं प्रणतोऽस्मि देवि कृपया दुर्गे प्रसीदाम्बिके। मातः कः परिवर्णितुं तव गुणं रूपं च विश्वात्मकं शक्तो देवि जगत्त्रये बहुगुणैर्देवोऽथवा मानुषः। तत्किं स्वल्पमतिब्रवीमि करुणां कृत्वा सुकीयैर्गुणैर्नो मां मोहय मायया परमया विश्वेशि तुभ्यं नमः। अद्य मे सफलं जन्म तपश्च सफलं मम यत्त्वं त्रिजगतां माता मत्पुत्री त्वमुपागता। धन्योऽहं कृतकृत्योऽहं मातस्त्वनिजलीलया नित्यापि मद्गृहे जाता पुत्री भावेन वै यतः। ॐ देवी शैलपुत्र्यै नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटानामालङ्कारभूषिता प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखे क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरः तारणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोजननी त्वं हि परमानन्दप्रदीयमान सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रींकार पातु वदने लावण्या महेश्वरी हुंकार पातु हृदयं तारिणी शक्ति स्वघृता फट्कार पातु सर्वांगे सर्वसिद्धि फलप्रदा। हिमालयराजकृत शैलपुत्री स्तुतिः। हिमालय उवाच। मातस्त्वं कृपया गृहे मम सुता जातासि नित्यापि यद्भाग्यं मे बहुजन्म जन्मजनितं मन्ये महत्पुण्यदं दृष्टं रूपमिदं परात्परतरां मूर्तिं भवान्या अपि माहेशीं प्रतिदर्शयासु कृपया विश्वेशि तुभ्यं नमः। श्रीदेव्युवाच। ददामि चक्षुस्ते दिव्यं पश्य मे रूपमैश्वरं छिन्धि हृत्संशयं विद्धि सर्वदेवमयीं पितः। श्रीमहादेव उवाच। इत्युक्त्वा तं गिरिश्रेष्ठं दत्त्वा विज्ञानमुत्तमं स्वरूपं दर्शयामास दिव्यं माहेश्वरं तदा। शशिकोटिप्रभं चारु चन्द्रार्धकृतशेखरं त्रिशूलवरहस्तं च जटामण्डितमस्तकं भयानकं घोररूपं कालानलसहस्रभं पञ्चवक्त्रं त्रिनेत्रं च नागयज्ञोपवीतिनं द्विपिचर्माम्बरधरं नागेन्द्रकृतभूषणम्। एवं विलोक्य तद्रूपं विस्मितो हिमवान् पुनः प्रोवाच वचनं माता रूपमन्यत् प्रदर्शय। ततः संहृत्य तद्रूपं दर्शयामास तत्क्षणात् रूपमन्यन्मुनिश्रेष्ठ विश्वरूपा सनातनी शरच्चन्द्रनिभं चारु मुकुटोज्ज्वलमस्तकं शङ्खचक्रगदापद्म हस्तं नेत्रत्रयोज्ज्वलं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं योगीन्द्रवृन्दसंवन्द्यं सुचारुचरणाम्बुजं सर्वतः पाणिपादं च सर्वतोक्षिशिरोमुखं दृष्ट्वा तदेतत्परमं रूपं सा हिमवान् पुनः प्रणम्य तनयां प्राह विस्मयोत्फुल्ललोचनः। हिमालय उवाच। मातस्तवेदं परमं रूपमैश्वरमुत्तमं विस्मितोऽस्मि समालोक्य रूपमन्यत्र दर्शय। त्वं यस्य सोऽह्यशोच्यो हि धन्यश्च परमेश्वरी अनुगृहीष्व मातर्मां कृपया त्वां नमो नमः। श्रीमहादेव उवाच। इत्युक्ता सा तदा पित्रा शैलराजेन पार्वती तद्रूपमपि संहृत्य दिव्यं रूपं समादधे। नीलोत्पलदलश्यामं वनमालाविभूषितं शङ्खचक्रगदापद्ममभिव्यक्तं चतुर्भुजम्। एवं विलोक्य तद्रूपं शैलानामधिपस्ततः कृताञ्जलिपुटः स्थित्वा हर्षेण महतायुतः। स्तोत्रेणानेन तां देवीं तुष्टाव परमेश्वरीं सर्वदेवमयीमाद्यां ब्रह्मविष्णुशिवात्मिकां। हिमालय उवाच। मातः सर्वमयि प्रसीद परमे विश्वेशि विश्वाश्रये त्वं सर्वं न हि किञ्चिदस्ति भुवने तत्त्वं त्वदन्यक्षिवे। त्वं विष्णुर्गिरिशस्त्वमेव नितरां धातासि शक्तिः परा। किं वर्ण्यं चरितं त्वचिन्त्य चरिते ब्रह्माद्यगम्यं मया। त्वं स्वाहाखिलदेवतृप्तिजननी विश्वेशि त्वं वै स्वधा। पितॄणामपि तृप्तिकारणमसि त्वं देवदेवात्मिका। हव्यं कव्यमपि त्वमेव नियमो यज्ञस्तपो दक्षिणा। त्वं स्वर्गादिफलं समस्तफलदे देवेशि तुभ्यं नमः। रूपं सूक्ष्मतमं परात्परतरं यद्योगिनो विद्यया शुद्धं ब्रह्ममयं वदन्ति परमं मातः सुदृप्तं तव। वाचा दुर्विषयं मनोतिगमपि त्रैलोक्यबीजं शिवे भक्त्याहं प्रणमामि देवि वरदे विश्वेश्वरी त्राहि माम्। उद्यत्सूर्यसहस्रभां मम गृहे जातां स्वयं लीलया देवीमष्टभुजां विशालनयनां बालेन्दुमौलिं शिवाम्। उद्यत्कोटिशशाङ्ककान्तिनयनां बालां त्रिनेत्रां परां भक्त्या त्वां प्रणमामि विश्वजननी देवी प्रसीदाम्बिके। रूपं ते रजताद्रिकान्तिविमलं नागेन्द्रभूषोज्ज्वलं घोरं पञ्चमुखाम्बुजत्रिनयनैः समुद्भासितं। चन्द्रार्धाङ्कितमस्तकं धृतजटाजूटं शरण्ये शिवे भक्त्याहं प्रणमामि विश्वजननी त्वां त्वं प्रसीदाम्बिके। रूपं ते शारदचन्द्रकोटिसदृशं दिव्याम्बरं शोभनं दिव्यैराभरणैर्विराजितमलं कान्त्या जगन्मोहनं। दिव्यैर्बाहुचतुष्टयैर्युतमहं वन्दे शिवे भक्तितः पादाब्जं जननि प्रसीद निखिल ब्रह्मादिदेवस्तु ते। रूपं ते नवनीरदद्युतिरुचि फुल्लाब्जनेत्रोज्ज्वलं कान्त्या विश्वविमोहनं स्मितमुखं रत्नाङ्गदैर्भूषितं। बिभ्राजद्वनमालया विलसितो रस्कं जगत्तारिणी भक्त्याहं प्रणतोऽस्मि देवि कृपया दुर्गे प्रसीदाम्बिके। मातः कः परिवर्णितुं तव गुणं रूपं च विश्वात्मकं शक्तो देवि जगत्त्रये बहुगुणैर्देवोऽथवा मानुषः। तत्किं स्वल्पमतिब्रवीमि करुणां कृत्वा सुकीयैर्गुणैर्नो मां मोहय मायया परमया विश्वेशि तुभ्यं नमः। अद्य मे सफलं जन्म तपश्च सफलं मम यत्त्वं त्रिजगतां माता मत्पुत्री त्वमुपागता। धन्योऽहं कृतकृत्योऽहं मातस्त्वनिजलीलया नित्यापि मद्गृहे जाता पुत्री भावेन वै यतः।